ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಜ್ಯೇಷ್ಠ ಮಾಸದ ಪ್ರಥಮ ಗುರುವಾರ ಮತ್ತು ಈ ಗುರುವಾರದ ದಿನ ನಾವು ಶ್ರೀ ಸಾಯಿನಾಥ ಗುರುಗಳ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ಸಾಯಿನಾಥ ಗುರುಗಳ 4 ಹೆಸರುಗಳಿವೆ. ಈ ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸರ್ವ ಕಷ್ಟ, ಭಯ ಮತ್ತು ದಾರಿದ್ರ್ಯ ದೂರವಾಗುತ್ತದೆ, ಇಚ್ಛೆ ಪಟ್ಟ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸಾಯಿನಾಥ ಗುರುಗಳ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ, ಶಾಪಗಳು ನಿವಾರಣೆಯಾಗುತ್ತವೆ ಮತ್ತು ದುರದೃಷ್ಟ ನಾಶವಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಜಾಯಿಂಟ್ ಪೇನ್ ಅಂದರೆ ಗಂಟು ನೋವು ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 1 ಚಮಚ ಶುಂಠಿಯ ಪುಡಿ, ಅರ್ಧ ಚಮಚ ಹಿಪ್ಪಲಿಯ ಪುಡಿಯನ್ನು 1 ಚಮಚ ಬೆಲ್ಲದ ಪುಡಿಯೊಂದಿಗೆ ಮಿಕ್ಸ್ ಮಾಡಿ ಒಂದು ಲೇಪವನ್ನು ತಯಾರಿಸಿ. ನಂತರ ಈ ಲೇಪವನ್ನು ನೋವಿರುವ ಗಂಟಿಗೆ ಹಚ್ಚಿ. ಆ ಲೇಪವು ಒಣಗಿದ ನಂತರ ಅಥವಾ 2 ಗಂಟೆಯ ನಂತರ ಆ ಲೇಪವನ್ನು ಸ್ವಲ್ಪ ಬಿಸಿಯಾಗಿರುವ ನೀರಿನಿಂದ ತೊಳೆಯಿರಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಸಾಯಿನಾಥಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಪ್ರಥಮಂ ಸಾಯಿನಾಥಾಯ, ದ್ವಿತೀಯಂ ದ್ವಾರಕಮಾಯಿನೇ, ತೃತೀಯಂ ತೀರ್ಥರಾಜಾಯ, ಚತುರ್ಥಂ ಭಕ್ತವತ್ಸಲೇ. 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 ಪ್ರಥಮಂ ಸಾಯಿನಾಥಾಯ, द्वितीयं द्वारकमायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं सायिनाथाय, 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 द्वितीयं द्वारकमायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले।